हरिः ओम्। अथ श्रीमद्भागवते महापुराणे अष्टमस्कन्धे पंचमोऽध्यायः। श्रीशुक उवाच राजन्नुदितमेतत्ते हरे कर्माघनाशनं गजेन्द्रमोक्षणं पुण्यं रैवतं त्वन्तरं शृणु। पंचमो रैवतो नाम मनुस्तामस सोदरः बलिविन्ध्यादयस्तस्य सुता अर्जुनपूर्वकाः। विभुरीन्द्रसुरगणा राजन् भूतरयादयः हिरण्यरोमा वेदशिरा ऊर्ध्वबाहुहादयो द्विजाः। पत्नी विकुण्ठा शुभ्रस्य वैकुण्ठैः सुरसत्तमैः तयोः स्वकलया जज्ञे वैकुण्ठो भगवान् स्वयं। वैकुण्ठः कल्पितो येन लोको लोकनमस्कृतः रमया प्रार्थ्यमानेन देव्या तत्प्रियकाम्यया। तस्यानुभावः कथितो गुणाश्च परमोदयाः भौमान् रेणुन् स विममे यो विष्णोर्वर्णयेत् गुणान्। षष्ठश्च चाक्षुषः पुत्रश्चाक्षुषो नाम वै मनुः पूरू पुरुषसुद्युम्न प्रमुखाश्चाक्षुषात्मजाः। इन्द्रो मन्त्रद्रुमस्तत्र देवा अप्यादयो गणाः मुनयस्तत्र वै राजन् हविष्मद्वीरकादयः। तत्रापि देवसम्भूत्यां वैराजस्याभवत्सुतः अजितो नाम भगवान् अंशेन जगतः पतिः। पयोधिं येन निर्मथ्य सुराणां साधिता सुधा ब्रह्माणोऽम्बसिद्धृतः कूर्मरूपेण मन्दरः। राजोवाच यथा भगवता ब्रह्मन् मथितः क्षीरसागरः यदर्थं वा यतश्चाद्रिं दधारम्भूचरात्मना यथामृतं सुरैः प्राप्तं किञ्चान्यद् अभवत्ततः। एतद्भगवतः कर्म वदस्व परमाद्भुतं त्वया सङ्कथ्यमानेन महिम्ना सात्वतां पतेः नातितृप्यति मे चित्तं सुचिरं तापतापितम्। सूत उवाच सम्पृष्टो भगवानेवं द्वैपायनसुतो द्विजाः अभिनन्द्य हरेर्वीर्यम् अभ्याचष्टुं प्रचक्रमे। श्रीशुक उवाच यदा युद्धे सुरैर्देवा बध्यमानाश्रितायुधैः गतासवो निपतिता नोत्तिष्ठेरन् स्म भूरिशः। यदा दुर्वाससः शापात् सेन्द्रालोकास्त्रयो नृप निष्क्रियाश्चाभवंस्तत्र नेषुरिज्यादयः क्रियाः। निशम्येतत् सुरगणा महेन्द्रवरुणादयः नात्यगच्छन् स्वयं मन्त्रैर्मन्त्रयन्तो विनिश्चयम्। ततो ब्रह्मसभां जग्मुर्मेरोर्मूर्धनि सर्वशः सर्वं विज्ञापयाञ्चक्रुः प्रणताः परमेष्ठिने। स विलोक्येन्द्रवायुवादीन् निःसत्त्वान् विगतप्रभान् लोकानमङ्गलप्रायान् असुरान् यथा विभुः। समाहितेन मनसा संस्मरन् पुरुषं परम् उवाचोत्फुल्लवदनो देवान् स भगवान् परः। अहं भवो यूयमथो सुरादयो मनुष्यतिर्यग्द्रुमघर्मजातयः यस्यावतारांशकला विसर्जिता व्रजाम सर्वे शरणं तमव्ययम्। न यस्य वध्यो न च रक्षणीयो नोपेक्षणीयादरणीयपक्षः
तथापि सर्गस्थितिसंयमार्थं दत्ते रजःसत्त्वतमंसि काले। अयं च तस्य स्थितिपालनक्षणः सत्वं जुषाणस्य भवाय देहिनां तस्माद्व्रजामः शरणं जगद्गुरुं स्वानां सनो धास्यति शंसुरप्रियः। श्रीशुक उवाच इत्याभाष्यसुरान् वेदाः सह देवैररिन्दम अजितस्य पदं साक्षात् जगाम तमसः परं तत्रादृष्टस्वरूपाय श्रुतपूर्वाय वै विभो स्तुतिमब्रूत दैवीभिर्गीर्भिस्तव हितेन्द्रियः तत्रादृष्टस्वरूपाय श्रुतपूर्वाय वै विभो ब्रह्मोवाच अविक्रियं सत्यमनन्तमाद्यं गुहाशयं निष्कलमप्रतर्क्यं मनोग्रयानं वचसा निरुक्तं नमामहे देववरं वरण्यं विपश्चितं प्राणमनोधियात्मनाम् अर्थेन्द्रियाभासमनिद्रमव्रणं छायातपौ यत्र न गृध्रपक्षौ तमक्षरं खं त्रियुगं व्रजामहे। अजस्य चक्रं त्वजयेर्यमाणं मनोमयं पञ्चदशारमाशु यदक्षमाहुस्तमृतं प्रपद्ये एकवर्णं तमसः परं तत् अलोकमव्यक्तमनन्तपारम् आसाञ्चकारोपसुपर्णमेनम् उपासते योगरथेन धीराः न यस्य कश्चातितर्तिमायां यया जनो मुह्यति वेदनार्थं तं निर्जितात्मात्मगुणं परेशं नमाम भूतेषु समं चरन्तम् इमे वयं यत्प्रियैव तन्वा सत्त्वेन सृष्टा बहिरन्तराभिः गतिं न सूक्ष्मां ऋषयश्च विद्महे कृतोऽसुराद्या इतरप्रधानाः पादौ मदीयं स्वकृतैव यस्य चतुर्विधो यत्र हि भूतसर्गः स वै महापुरुषात्मतन्त्रः प्रसीदतां ब्रह्म महाविभूतिः। अम्भस्तु यद्रेत उदारवीर्यं सिद्ध्यन्ति जीवन्त्युत वर्धमानाः लोकायथोऽर्थाखिललोकपालाः प्रसीदतां नः स महाविभूतिः। सोमं मनो यस्य समामनन्ति दिवौकसां वै बलमन्धायुः ईशो नगानां प्रजनः प्रजानां प्रसीदतां नः स महाविभूतिः। अग्निर्मुखं यस्य तु जातवेदा जातः क्रियाकाण्डनिमित्तजन्म अन्तः समुद्रेऽनुपचन् स्वधातून् प्रसीदतां नः स महाविभूतिः। यच्चक्षुरासीत् तरणीर्देवयानं त्रयीमयो ब्रह्मण एष धिष्ण्यं द्वारं च मुक्तेरमृतं च मृत्युः प्रसीदतां नः स महाविभूतिः। प्राणादभुद्यस्य चराचराणां प्राणसहो बलमोजश्च वायुः अन्वस्म सम्राजमिवानुगा वयं प्रसीदतां नः स महाविभूतिः। श्रोत्राद्दिशो यस्य रुदश्चखानि प्रजग्निरेखं पुरुषस्य नाभ्याः सुशरीरकेतः प्रसीदतां नः स महाविभूतिः। बलान् महेन्द्रस्त्रिदशः प्रसादान् मान्योर्गिरीशो धिषणाद्विरिञ्चः खेभ्यश्च छन्दांसि ऋषयो मेढ्रतः कः प्रसीदतां नः स महाविभूतिः। श्रीर्वक्षसः पितरश्छायया सन्
धर्मस्तनाद् इतरः पृष्ठतो भूत् धैर्यस्य शीर्ष्णोऽप्सरसो विहारात् प्रसीदतां न स महाविभूतिः। विप्रो मुखं ब्रह्म च यस्य गुह्यं राजन्यासीत् भुजयोर्बलं च ऊर्वोर्विडोज्जोऽङ्घ्रिरवेदशूद्रौ प्रसीदतां न स महाविभूतिः। लोभोदरात् प्रीतिरुपर्यबुद्युतिर्नस्तपशव्यः स्पर्शेन कामः भुवोर्यमः पक्ष्मभवस्तु कालः प्रसीदतां न स महाविभूतिः। द्रव्यं वयः कर्मगुणान् विशेषं यद्योगमाया विहितान् वदन्ति यद्दुर्विभाव्यं प्रबुधापबाधं प्रसीदतां न स महाविभूतिः। नमोस्तु तस्मा उपशान्तशक्ते स्वराज्यलाभ परिपूरितात्मने गुणेषु माया रचितेषु वृत्तिभिर्न सज्जमानाय नभस्वदूते। सत्वं नो दर्शयात्मानम् अस्मात् करणगोचरं प्रपन्नानां दिदृक्षूणां सस्मितं ते मुखम्बुजं तैस्तैः स्वेच्छाधृतैरूपैः काले काले स्वयं विभो कर्म दुर्विषहं यन्नो भगवान्स्तत्करोति हि। क्लेशभूर्यल्पसाराणि कर्माणि विफलानि वा देहिनां विषयार्थानां न तथैवार्पितं त्वयि। नावमः कर्मकल्पोऽपि विफलायेष्विरार्पितः कल्पते पुरुषस्यैव सात्मा दयितो हितः यथा हि स्कन्धशाखानां तरोर्मूलावसेचनम् एवमाराधनं विष्णोः सर्वेषामात्मनश्च हि। नमस्तुभ्यम् अनन्ताय दुर्वितर्क्यात्मकर्मणे निर्गुणाय गुणेशाय सत्वस्थाय च साम्प्रतं। हरिः ओम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे अमृतमथने पंचमोऽध्यायः। श्रीकृष्णार्पणमस्तु।